Srimad Bhagavatam, Canto 1, Creation, Chapter 13, Dhritarashtra quits home. Suta uvaca vidurasthirtayatrayam maitreyad atmanogatim nyatva gadhastinapuram taya bapta vipitsitaha yavata krutavan prashnan kshatta kaushara bhagrataha जातैका भक्तिर्गोविन्दे धेभ्यश्चोपररामः तं बन्धुमागतं दृष्ट्वा धर्मपुत्रसहानुजः धृतराष्ट्रो युयुत्सुश्च सूतशारद्वतप्रुता गान्धारी द्रौपदी ब्रह्मन् सुभद्रा चोत्तरा कृपी अन्याश्च झामय पाण्डोर्ज्ञातयः ससुतास्त्रियः प्रत्युज्जग्मुप्रहर्षेण प्राणं तन्वैभागतम् अभिसङ्घम्य विधिवत् परिष्वङ्गाभिवादनैः मुमुचु प्रेम बाष्पौगम् विरहौत्कण्ठ्यकातराः राजा तम् अर्हयां चक्रे कृतासनपरिग्रहम् तं भुक्तवन्तं विश्रान्तम् आसीनं सुखमासने प्रश्रयावनतो राजा प्राह तेषां च शृण्वताम् युधिष्ठिर उवाच अपि स्मरतनो युष्मत् पक्षच्चायासमेदितान् विपद्घनाद्विषाज्ञादेर्मोचिता यत्समातृकाः खयावृत्त्यावर्तितं वश चरद्भिक्षितिमण्डलम् धीर्तानि क्षेत्रमुख्यानि सेवितानीह भूतले भवद्विधा भागवतास्धीर्तभूता स्वयं विभो धीर्तीकुर्वन्ति तीर्थानि स्वान्तस्तेन गधाभृता अपि न सुहृदस्तात बान्धवा कृष्णदेवताः दृष्टाश्रुता वा यदवः स्वपुर्यां सुखमासते इत्युक्तो धर्मराजेन सर्वं तत्समवर्णयत् यथानुभूतं क्रमशो विना यदुकुलक्षयम् नन्वप्रियं दुर्विषहम् नृणां स्वयम् उपस्थितम् नावेदयत् स करुणो दुःखितान् द्रष्टुमक्षमः कञ्चित् कालम् अतावात्सीत् सत्कृतो देववत्सुखम् भ्रातुर्ज्येष्ठस्य श्रेयस्कृत् सर्वेषां सुखमावहन् अबिभ्रत् अर्यमादण्डम् यतावद् अगकारिषु यावद्दधारशूद्रत्वम् शापाद्वर्षशतं यमः युधिष्ठिरो लब्धराज्यो दृष्ट्वा पौत्रं कुलन्दरम् भ्रातृभिर्लोकपालाभैर्मुमुदे परया श्रिया
एवं गृहेषु सक्तानां प्रमत्तानां तदीहया अत्यक्रामत् अविज्ञातः कालः परमदुस्तरः विदुरस्तदपि प्रेत्य धृतराष्ट्रम् अभाषत राजन्निर्गम्यतां शीघ्रम् पश्येदं वयमागतम् प्रतिक्रियानयस्येह कुतश्चित् कर्हिचित् प्रभो स एष भगवान् कालः सर्वेषां नः समागतः येन चैवाभिपन्नोऽयम् प्राणैः प्रियतमैरपि जनसद्योऽभियुज्येत किमुतान्यैर्दनादिभिः पितृभ्रातृसुहृत्पुत्रा हतास्ते विगतं वयम् आत्मा च जरया ग्रस्तः परगेहम् उपाससे अन्धपुरैव बधिरो मन्दप्रज्ञाश्च साम्प्रतम् विशीर्णधन्तो मन्दाग्निः सरागकपमुद्वहन् अहो महीयसी जन्तोर्जीविताशायता भवान् भीमापवर्जितं पिण्डम् आदत्ते गृहपालवते अग्निर्निसृष्टो दत्तश्च गरोदाराश्च दूषिताः हृतं क्षेत्रं धनं येषाम् तत्तैरसुभिः क्रियते तस्यापि तव देहोऽयम् कृपणस्य जिजीविषोः परैत्यनिच्यतो जीर्णो जरया वाससि इव गतस्वार्थम् इमं देहम् विरक्तो मुक्तबन्धनः अविज्ञातगतिर्जह्यात् स वै धीर उदाहृतः यस्मात् परतो वेह जातनिर्वेद आत्मवान् हृदि कृत्वा हरिं गेहात् प्रव्रजेत् स नरोत्तमः अतो धीचीं दिशं यातु स्मैरज्ञातगतिर्भवान् इथोर्वाक्प्रायशः कालः पुंसां गुणविकर्षणः एवं राजा विदुरेणानुजेन प्रज्ञाचक्षुर्बोधित आजमीडः छित्त्वा स्वेषु स्नेहपाशान् द्रढिम्नो निश्चक्राम भ्रातृसन्दर्शिताद्वा पतिं प्रयान्तं सुबलस्य पुत्री पतिव्रता चानुजगाम साध्वी हिमालयं न्यस्तदण्डप्रहर्षम् मनस्विनाम् इव सत्सम्प्रहारः अजातशत्रुकृतमैत्रो हुताग्निर्विप्रान्नत्वातिलघो भूमिरुक्मैः गृहं प्रविष्टो गुरुवन्दनाय न चापश्यत्पितरौ सौभलीं च तत्र सञ्जयमासीनम् पप्रच्छोद्विग्नमानसः खावल्गणिग्वनस्तातो वृद्धो हीनश्च नेत्रयोः अम्बा च हतपुत्रार्ता पितृव्यक्वगतः सुहृते अपि मय्यकृतप्रज्ञे हतबन्धुसभार्यया आशंसमानश्रमलम् गङ्गायां दुःखितो पतते पितर्युपरते पाण्डौ
सर्वान्न सुहृदर्षिषून् अरक्षतां व्यसनतः पितृव्यौपगतापितः। सूत उवाच कृपया स्नेहवैक्लव्यात् सूतो विरहकर्षितः आत्मेश्वरम् अचक्षाणो न प्रत्याहाति पीडितः। विमृज्याश्रूणि पाणिभ्याम् विष्टव्यात्मानमात्मना अजातशत्रुं प्रत्यूचे प्रभोपादावनुस्मरन्। सञ्जय उवाच नाहं वेद व्यवसितं पित्रोर्वकुलनन्दन गान्धार्या वा महाबाहो मुषितोऽस्मि महात्मभिः। अता जघाम भगवान् नारदः सह तुम्बुरुः प्रत्युत्थायाभिवाद्याः सानुजाभ्यर्चयन्मुनिम्। युधिष्ठिर उवाच नाहं वेद गतिं पित्रोर्भगवन्पगतापितः अम्बावाहतपुत्रार्ता वगता च तपस्विनी। कर्णधार इवापारे भगवान् पारदर्शकः अतापभाषे भगवान् नारदो मुनिसत्तमः। नारद उवाच मा कञ्चन शुचो राजन् यदीश्वरवशं जगत् लोकासफाला यस्येमे वहन्ति बलिमीशितुः। स संयुनक्ति भूतानि स एव वियुनक्ति च यथा गावो नसि प्रोतास्तन्त्यां बद्धाश्च धामभिः वाक्तन्त्यां नामभिर्बद्धा वहन्ति बलिमीशितुः। यथा क्रीडोपस्कराणां संयोगविगमाभिः इच्छया क्रीडितुं स्यातां तथैवेषेच्छया नृणाम्। यन्मन्यसे ध्रुवं लोकम् अध्रुवं वा न चोभयम् सर्वथा न हि शोच्यास्ते स्नेहात् अन्यत्र मोहजात्। तस्माज्जह्यन्गवैक्लव्यम् अज्ञानकृतमात्मनः कथं त्वनाथा कृपणा वर्तेरंस्ते च मां विना। कालकर्मगुणादीनो देहोऽयं पाञ्चभौतिकः कथम् अन्यांस्तु गोपायेत् सर्पग्रस्तो यथा परम्। अहस्तानि सहस्तानाम् अपदानि चतुष्पदाम् फल्गूनि तत्र महताम् जीवो जीवस्य जीवनम्। तदिदं भगवान् राजन् एक आत्मात्मनां स्वदृक् अन्तरोऽनन्तरो भाति पश्यतं माययोरुदा। सोऽयम् अद्य महाराज भगवान् भूतभावनः कालरूपोऽवतीर्णोऽस्याम् अभावाय सुरद्विषाम्। निष्पादितं देवकृत्यम् अपशेषं प्रतीक्षते तावद्यूयम् अवेक्षत्वम् भवेद्यावत् इहेश्वरः। धृतराष्ट्रः सह भ्रात्रा गान्धार्या च स्वभार्यया दक्षिणेन हिमवत्
ऋषीणाम् आश्रमं गतः स्रोतोभिः सप्तभिर्यावै स्वर्धुनी सप्तदा व्यदात् सप्तानां प्रीतये नाना सप्तस्रोत प्रचक्षते स्नात्वानुसवनं तस्मिन् हुत्वा चाग्नीन् यथा विधि अपक्ष उपशान्तात्मा स आस्ते विगतैषणः जितासनोजितश्वासः प्रत्याहृतषडिन्द्रियः हरिभावनयाद्वस्त रजः सत्त्वतमोमलः विज्ञानात्मनि संयोज्य क्षेत्रज्ञे प्रविलाप्यतम् ब्रह्मण्यात्मानमादारे घटाम्बरमिवाम्बरे त्वस्तमाया गुणोदर्को निरुद्धखरणाशयः निवर्तिता किलाहार आस्ते स्थाणुरिवाचलः तस्यान्तरायो मयि बाभूः संयस्ता किल कर्मणः स वा अद्यतनात् राजन् परतः पञ्चमेहनी खलेवरं हास्यति स्मम् तच्च भस्मी भविष्यति दह्यमानेऽग्निभिर्देः पत्युपत्नी सहोटजे बहिस्थिता पतिं साध्वी तमग्निम् अनुवेक्ष्यति विदुरस्तु तदाश्चर्यम् निशाम्य कुरु नन्दन हर्षशोकयुतस्तस्माद् खन्तातीर्थनिषेवकः इत्युक्त्वा तारुहत् स्वर्गम् नारदः सह तुम्बुरुः युधिष्ठिरो वचस्तस्य हृदि कृत्वा जहाच्युचः।